नमो भगवते वासुदेवाय सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनमभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभं सूताख्याहि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् माया मोहनिरासश्च वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायौ जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनम् कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदम् प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगी दुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते ह्यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते भिधास्यामि सावधानतनया शृणु। कालव्यालमुखाग्रास त्रासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भाषितम्। एतस्मादपरं किञ्चिन् मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथा वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वकार्य कुशलः सुरः कथा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयताम् प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्येवं तदा देवाञ्जहासः। अभक्तास्ताश्च विज्ञाय न ददौ स्वकथामृतम्। श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत्साधनान्यजः। लघून्यन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकम्। सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा सप्ताहश्रवणविधिः कुमारैतस्य भासितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगं कुत्र तैषः। सूत उवाच अथ ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुकेन मम यत्प्रोक्तं
रहसिष्यं विचार्य च एकदा हि विशालायां चत्वार ऋषयो मलः सत्संगार्थं समायाता ददृशुस्तत्र नारदं कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणम् नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिच्छर्म मनसन्तोषकारकम् कलिना धर्ममित्रेण हरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरम्भभरिणो जीवा वराकः कूटभाषिणः मन्दः सुमन्दमतयो मन्दभाग्या ह्युपद्रुतः पाखण्डनिरतः सन्तो विरक्तः सपरिग्रहः तरुणी प्रभुता गेः शालको बुद्धिदायकः कन्या विक्रयणो लोभात् दम्पतीनां च कलकनम् आश्रमा यवनैरुद्धास्तीर्थानि सरितस्तथा देवता यत नान्यत्र दुष्टैर्नष्टानि भूरिश न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमहम् यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वरः एका तु तरुणी तत्र निसन्ना खिन्नमानसः वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयो पुरः दश दिक्षु निरीक्षन्ति रक्षितारं निजं वपुः वीज्यमाना शतशस्त्रिर्विबोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकम् मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भो भो साधु क्षणं तिष्ठ मचिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेत् भूरि भवतो दर्शनं तदा नारद उवाच कासि त्वं का विमौचेम नार्यः का पद्मलोचनः वद देवि सविस्तारम् स्वस्य दुःखस्य तारणम् बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यमानौ कालयोगेन जर्जरौ गंगाद्या सरितश्चेमा मत्सेवार्थं समागतः तथापि न च मे श्रेयः सेवितायः सुरैरपि इदानीं शृणु मद्वार्तां सचितस्त्वं तपोधन वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलैर्योगात्
पुत्राभ्यं सह मन्दताम् वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक् श्रेष्ठरूपा तु साम्प्रतम् इमौ तु सैतावत्र सुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् श्रुतौ वृद्धा विमौ कुतः त्रयाणं सहचारित्वा द्वैपरीत्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत् वानघे न विषादस्त्वया कार्यो हरिः संते करिष्यति सूत उवाच क्षणमात्रेण तं ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्वावाहिते बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साठ्य दुष्कर्मकारिणः इह सन्तो विषीदन्ति प्रहस्यन्ति ह्यसाधवः धत्ते धैर्यं तु यो धीमान् स्वधीरः पंडितो यथा अस्पृश्यानमवालोक्यें शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावन् जारामपि मुञ्चतः किञ्चिदात्मसुखेनेह सुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यः शुचिः कलिः प्रवृत्ते तु कलौ सर्व सारः कुत्र गतो महान् करुणापरेण हरिण्याप्य धर्मः कथमीक्षते इमं मे संशयः छिन्धि तद्वाच्वा सुखी तास्म्यहं नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रं कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्षमां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवत्सरणं गतः न मया मारिणीयोऽयं सारंग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभ्यते सम्यक् कलौ केशवकीर्तनात् एकैकारं कलिं दृष्ट्वा सारवत्सार नीरसं विष्णुराथ स्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः अत्युग्र भूरि कर्माणो नास्तिकारौरवाज्जनः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः काम क्रोध महालोभ तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चा यजाल्लोभाद् द्यम्भात् पाखण्डसंश्रयात् शस्त्रानभ्यै सनाञ्चैव योगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा
अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र संप्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसार स्थले स्थले अयं तो युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः श्रुत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम् जयति जगति मायां यस्य कायाधवस्ते वचन रचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। ओम